ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयम् अथ अष्टमस्कन्धः। षट्विंशतितमं दशकम्। गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पान्त्यकण्ठादिराजः त्वद्भक्तात्मा चन्द्रनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भू कुम् कुम्भोद्भूतिः सम्भृत क्रोधभारः स्तब्धात्मा त्वं हसित हस्तिभूयं भजेतीं शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तिद्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्बोधेर्मध्यभाजि त्रिकूटे क्रीडन् शैले यूथपात् यूथपो यूथपो यौवशाभिः सर्वान् जन्तूनत्यवर्तिष्ठ शक्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यत् यूतैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकाणाम् त्वत्सेवाया वैभवात् दुर्निरोधं युध्यन्तं तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्ता प्राक्तन ज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन् निर्विशेषात् मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्माचार्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् दाक्ष्यारूढः प्रेक्षितो भूः पुरस्तात्
हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यां व्यधारी गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद् वृत्तं त्वाञ्च माञ्च प्रगेयः घायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वम् इत्युक्त्वैनं तेन सार्धं गतस्त्वम् दिश्यौ विष्णु पाहि वातालयेश दिश्यौ विष्णु पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षट्विंशतिदशं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयं सप्तविंशतितमं दशकम् क्षीराब्धिमतने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्त दिव्यमाल्यम् शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्र प्रतिभृतिते शशाप शक्रम् काक्षान्तिस्त्वदिततरे त्वदित काक्षान्तिस्त्वदितरदेव देवतांशजानां काक्षान्तिस्त्वदितरदेवतांशजानाम् शापेन प्रथितजरेत निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाध्याः कमलजमेत सर्वदेवाः निर्वाणप्रभव समम् भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरतपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवती दानवै सुरौखे मन्थानं नयति मदने सन्तानं नयति मदेन मन्दराद्रिम् सन्धानं कृतवती दानवै सुरौखे मन्थानं नयति मतेन मन्दराद्रिम् भ्रष्टेऽस्मिन् बदरिमिवोद्वहन् खगेन्द्रे सद्यस्थौ विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिवरत्रां पाथोद्धौ विनिहित सर्वबीजजाले प्रारब्धे मथनवितौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् क्षुब्धाद्रौ क्षुपितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने
देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनुं कठोरपृष्ठाम् वज्रादिस्थिरतरकर्परेण विष्णु विस्तारात् परिगतलक्षयोजनेन अम्बोधे कुहरगतेन वर्ष्मना त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तडा धराधरेन्द्रे निर्मेथुर्धृतमिह सम्मदेन सर्वे आविश्य द्वितीय गणेऽपि सर्पराजे वैवश्यं परिशमयन् नवीवृतस्तान् वैवश्यं परिशमयन् नवीवृतस्तान् उद्धाम भ्रमणज नमद्गिरीन्द्रन् यस्तैकस्थिरतर हस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरशादयः प्रमोदात् उद्भ्रान्तानुनुवुरुपात् पुष्पवर्षाः दैत्यौघे भुजगमुखानि निलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्थे कारुण्यात् तव किल देववारिवाः कारुण्यात् तव किल देववारिवाः प्रावर्षन्नमरगणान् न दैत्यसङ्खान् प्रावर्षन्नमरगणान् न दैत्यसङ्खान् उद्भ्राम्यद् बहुमिति नक्रचक्रवाले तत्राब्धौ चिरमथितोऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमतने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ अष्टविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मी स्वयंवर वर्णनम् अमृतोत्पत्तिवर्णनं च गरलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ पवत्प्रयार्थम् विमथत्सु सुरासुरेषु जाता सुरभिस्तामृषिशून्यधास्त्रिधामन् सुरभिस्तामृषिशून्यधास्त्रिधामन् हयरत्नमभूदत्ते भरत्नम् द्युतरुश्चाप्सरसुरेषु ताम्नि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः
सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृते तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्य पिञ्चन् ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपाति मुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीम् अभिषेकजलानुपादिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीम् मणिकुण्डलपीतचेलहार प्रमुखैस्तामरादयोन्वभूषन् वरनस्त्रजमात भृङ्गनादा दधति सा कुचकुम्भ मन्दयाना पदशिञ्चित मञ्जुनूपुरात्मा कलितव्रीलविलासमाससाद गिरिशद्रुहिणावि गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावाम् त्वदुरो दीक्षण श्रीपरिवृष्ट्या परिपुष्टयाम पुष्टमास विश्वम् त्वदुरो विलासत्तदीक्ष्ण श्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानी मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्व मेनाम् अतिसम्माननया महासुरेभ्यः अतिसम्माननया महासुरेभ्यः तरुणां बुधसुन्दरस्तदा ननु धन्वन्तरि रुत्थितोऽम्बुराशेः ननु धन्वन्तरि रुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश अमृतं कलशे वहन् कराभ्या अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथनं कालकूटाद्युत्पत्तिवर्णनं लक्ष्मी स्वयंवर वर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकोनत्रिंशत्तमं दशकम् देवानाम् अमृतोपलब्धि प्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तानव शरणा
ननु नीयदेवान् दैत्येषु दानशरणाम् ननु नीयदेवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत्स्वयूथ्य कलह दितिजा बभूवुः उद्यत्स्वयूथ्य कलह दितिजा बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्कुरान्त्वं कुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्व दुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुदामि मामित्यारूढराग विवशा नभिया च तोमून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितान् तानि सुविश्वसितान् तानि मोदात् सुधा कलशमेषु ददत्सु सात्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणः दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पंक्तिप्रभेद विनिवेशित तवेद इत्याह पंक्तिप्रभेव विनिवेशत देव दैत्याः लीला विलास गतिभिः समदा सुधान्ताम् अस्मा स्वीयं प्रणयिनीत्य सुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुदान् सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्ध परिपीत सुधंव्यलावीः त्वत्तः सुदाहरणयोग्य फलां परेषु दत्त्वा गते त्वयि सुरैः खलु देत्य गृह्णन् घोरेऽथ मूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहा विरासीः त्वं कालनेमिमथ मुखाञ्जघन्थ शक्रो जघान बलिजम्भवलान् सपाकान् शुष्कार्द्रदुष्करवथे नमुचौचसूलूने फेनेन नारदगिरान् यरुणोरणन्त्वम् योषा वपुर्धनुज मोहन माहितन्ते श्रुत्वा निलोकन कुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पतन्ते स्तुत्वा ब्रवीदभिमतन् त्वमथोतिरोधाः आरामसीमनि च कन्दुकघातलील लोलायमाननयनां कमनीं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसनान् मनोभू वेगादनङ्गरिपुरङ्गसमालिलिङ्ग त्वामेष वीक्ष्य विगलद्वसनं मनोभुवेगाद नङ्गरिपुरङ्गसमालिलिङ्ग
भूयोऽपि विद्रुतवतीमुपधाव्य देवः वीर्यप्रमोक्ष विकसत् परमार्थबोधः वीर्यप्रमोक्ष विकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववातनिकेतनाथ तत्रादृशस्त्वमववातनिकेतनाथ इति श्रीमन्नारायणीये देवानाममृतोत्लब्धिप्रकारवर्णनं नाम 39तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 30तमं दशकं वामनावतारवर्णनम्। शक्रेण संयति हतोऽपि बलिर्महात्मा। शक्रेण संयति हतोऽपि बलिर्महात्मा। शुक्रेण जीविततनुः क्रतुवर्धितोष्मा। विक्रान्तिमान् भयनिलीन सुरान् त्रिलोकीम्। चक्रे वशे स तव मुखाद् भीतः। पुत्रार्तिदर्शनवशददितिर्विषण्णा। तङ्काश्यपन् निजपतिं शरणं प्रपन्ना। त्वत्पूजनं तदुदितं हि पयोव्रताख्यम्। स्वाद्वादशाः हमचरत् त्वयि भक्तिपूर्णा। तस्यावधौ त्वयि निलीन मतेरमुष्याः। श्यामश्च दुर्भुज वपुः स्वयमाविरासीः। नम्राञ्च तामिह भवतनयो भवेयम्। गोप्यं मदीक्षणमिति प्रलपन्नयासीः। त्वं काश्यपे पतसि सन्निधत्तदानीं। प्राप्तोऽसि घत्वमथितेः प्रणुतो विधात्रा। प्रासूत च प्रकट वैष्णव दिव्यरूपम्। साद्वादशी श्रवण पुण्यदिने भवन्तम्। पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः। हर्षाकुले सुरगणे कृततूर्य घोषे। भद्वाज्जलिं जय जयेति नुतः पितृभ्यां। भद्वाञ्जलिं जय जयेति नुतः पितृभ्यां। त्वन्तत्क्षणे पदुतमौ वटुरूपमाधाः। तावत् प्रजापतिमुखैरुपनीय वलयादिभिरर्च्यमानः। देदीप्यमानवपुरीश कृताग्निकार्यः। त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम्। गात्रेण भाविमहिमोचित गौरवं प्राक् व्यावृण्वतेव धरणीं चलयन् नयासीः।
छत्रं परोष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालाम् आसे दूषित्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारः योगी निकोयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृकुभिर्महसाभिभूतैः त्वां रम्य रूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुहृदि परिनिज्य पादौ तत्तायमन्वधृतं मूर्धनि तीर्थं भक्त्या समेत्य सुकृति परिनिज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थं प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतो नुतदितन् दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् सा त्वं विभो गुरुपुरालय पालयेथाः सा त्वं विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम 30तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ 31तमं दशकम् बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन् न चितरचयन् नञ्जलिं संजगाद मत्तः किन्ते समभिलषितां विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामः क्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहि तितुनिगदिते कस्य हास्यन्न वा स्यात् सर्वं देहि तितुनिगदिते कस्य हास्यन्न वा स्यात् विश्वेशन्मान् त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणकिममुने यालपत्वां सदृप्यन् यस्मान्दर्पा त्रिपदपरिपूर्त्य क्षमः क्षेमवादान् बन्धन् चासा वगमददर्पोऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्त्येऽस्मिन् वरद भवते दातु कामे ततोऽयं दैत्याचार्यस्तव खलु परीक्षार्थिनः
प्रेरणातम् मामादेयं हरिरयमिति व्यक्तमेव भभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रापयत् तोयपूर्वम् निस्सन्देहन् दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने ऋषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च ददिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृथदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन् निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो रसिचदपुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षान् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरिन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्तवनुमतिमृते भर्तुरारब्ध युद्धाः देवोपेतै भवदनुचरैः सङ्गताभङ्गमापन् कालात्माया वसति पुरतोऽप्यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः पाशैर्बद्धम् पदकं पतिना दैत्यमुच्चैरवादी तार्तीकन् दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकं कम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वां प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयीं वासवत्वं च पश्चात् लोकस्तेस्तु त्रिदिव विजयीं वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णावबलिं तम् विप्रैः सन्तानितमखवरः पाहि वातालयेश विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम 31तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 32तमं दशकं मत्स्यावतारवर्णनम्।
पुरा हयग्रीव महासुरेण पुरा हयग्रीव महासुरेण षष्ठान्तरान्तो व्यदकाण्डकल्पे निद्रोन्मुख ब्रह्ममुखाधृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथाः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितौ विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कूपम् वापिंसरश्चान शिशे विभो त्वम् वापिंसरश्चान शिशे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदृक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् युद्घूर्णमानः शरणय्ययौ त्वाम् धरान् त्वदादेशकरीमवाप्तां नौरूपिणी मारुरुहस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वन्मम्बुधेरविरभूर्महीयान् झषाकृति योजनलक्ष दीर्घां दधानमुच्चैस्तरतेजसन्त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुःख्या त्वतुङ्गशृङ्गे तरणिं बबन्धुः तरणिं त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोऽपि दिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रत भूमिपन्तम् वैवस्वताख्यं मनुमादधानः क्रोधाद्धयग्रीवमभिधृतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चि ये प्रीतिहृदे ददानः प्रपञ्चनागारपते प्रभायाः विरिञ्चि ये प्रीतहृते ददानः प्रभञ्चनागारपते प्रपायाः
इति श्रीमन्नारायणे मत्स्यावतारवर्णनं नाम 32तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।